सुमुखस्यैकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैकानि नामानि शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्गते चैव विघ्नस्तस्य न जायते। शुक्लां वरदरं देवां शशिवर्णं चतुर्भुजां प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये वेदार्थसिद्ध्यर्थं बोधितो यासुरासुरैः सर्वमङ्गलं तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलमेषां हृदयस्थो भगवान् मङ्गलाय तनोहरे। तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते त्र्यङ्गयुगा स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां परा।